घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम् सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम् जटाजूटसमायुक्ते लोलजिह्वान्तकारिणि द्रुतबुद्धिकरे देवि त्राहि मां शरणागतं सौम्यक्रोधरे रूपे चण्डरूपे न ते सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतं जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवि त्राहि मां शरणागतम् ह्रूं ह्रूं करमये देवि बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम् बुद्धिं देहि यशो देवि कवित्वं देहि देवि मे मूढत्वं च हरेर्देवि त्राहि मां शरणागतम् इन्द्रादिविलसद्वन्द्ववन्दिते करुणामयी तारे ताराधिनाधास्ये त्राहि माम शरणगतम् अष्टम्यां चतुर्दश्यां नवम्यां यः पठे नरः क्षणमासै सिद्धीमात्मोति नात्र कार्या विचारणा मोक्षार्धे लभते मोक्षाम् धनार्धे लभते धनम् विद्यार्धे लभते विद्यां तर्कवा तर्कव्याकरणादिकम् इदं स्त्र पठेदस्तो सतत श्रद्धया शु क्षय यां महाप्रज्ञा प्रजाते पीड़ायांवा संग्रा दाने तथा भये यईद स्त्रोत्र शुभम तस्या संशय प्रणम्यस्तुवाचा योनि मुद्रा इति श्रीनीलसरस्वतीस्तोत्रम्